ऋषिर्उवाच निशुम्भं निहन्तं दृष्ट्वा भ्रातरं प्राणसम्मितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावलेपदुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे चातिमानिनी। देव्य उवाच एकैवाहं जगत्यत्र द्वितीया का ममापरा पश्य यथा दुष्टा मय्येव विशन्त्यो मद्विभूतयः। ततः समस्तास्ता देव्यो ब्रह्मणि प्रमुखालयं तस्या देव्यास्तनौ जग्मुरेकैवास्तित्तदाम्बिका। देव्य उवाच अहं विभूत्वा बहुभिरिह रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिर्उवाच ततः प्रवृते युद्धं देव्याः शुम्भस्य चोभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणम्। शरवर्षैः स्थितैः शस्त्रैस्तथा चास्त्रैः सुदारुणैः तयोर्युद्धमयोद्भूयः सर्वलोकभयङ्करम्। दिव्यान् अस्त्राणि शतशो मुमुचे यान्यादाम्बिका बभग्नतानि दैत्येन्द्रस्तत्प्रति घतकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रा हृजा करोच्चारणादिभिः। ततः शरशतैर्देवीम् आच्छादयत सोऽसुरः सापि तत्कुपिता देवी धनुच्छिच्छेदचेषुभिः चिन्ने धनुषु दैत्येन्द्रस्तथा शक्तिमथा ददे छिच्छेददेवी चक्रेण तामभ्यस्सकरे स्थितां ततः खण्डमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत्तादा देवीं दैत्यानामाधिपेश्वरः तस्या पततये वासु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैः सितैर्बाणैर्चर्मचार्ककरामलम् हतास्वः पततये वासु खड्गं चिच्छेदचण्डिका जग्राहमुद्गरं घोरम् अम्बिका निधनोद्यतः चिच्छेदपततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यद्धावत्तं मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनूरस्य ताडयत् तलप्रहाराभिहतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तदुत्थितः उत्पत्य प्रगृहो यच्छैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युधे तेन चण्डिका नियुद्धं खे तदा दैत्य चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धा मुनिविस्मयकारकम् ततो नियुद्धं सुचिरं
कृत्वा तेनाम्बिका सहा उत्पाट्य भ्रमयामास क्षिक्षेप धरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगवान् अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायन्तं ततो देवी सर्वदैत्यजनेश्वरम् जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सगतासुः पपातोर्व्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथ्वीं स्वाब्धिद्वीपां सपर्वताम् ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वाप्स्यमतीवाप निर्मलं च भवन्नभः उत्पातमेघाः शोल्का ये प्रागा संस्थिते समं ययुः सरितो मार्गवाहिन्यस्तदा संस्त्रपातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुन्निहते तस्मिन् गन्धर्वललितं जगुः आवादयंस्तथैवान्ये ननृतुश्चाप्सरो गणाः वपुः पुण्यास्तथा वाताः सुप्रभो बुद्धिवाकरः जज्ज्वलुच्चाग्नयः शान्ताः शान्तदिग्जनितस्वनः स्वस्य स्त्री मार्कण्डेयपुराणे सावन्निके मन्वन्तरे देवे महत्ये शुम्भोवधो नाम दशमोऽध्यायः समाप्तम् आहुति ॐ क्लीं जयन्ती साङ्गायै सशक्तिकायै सपरिवारायै सवाहनायै कामेश्वरायै महा आहुतिं समर्पयामि नमः स्वाहा।